श्रीललितायै नमः। श्रीललिता पञ्चरत्नं स्तोत्रम् प्रातः स्मरामि ललितावदनारविन्दं बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मंदस्मितं मृगमदोज्ज्वलफालदेशं प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानाम् प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूरां प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललितापञ्चकं मा ललितार्पणमस्तु। प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानाम् प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतम्
पद्मासनादि सुरनायक पूजनीयम् पद्मांकुशध्वज सुदर्शन लांछनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्त वेद्य विभवां करुणानवद्यां विश्वस्य सृष्टि विलय स्थिति हेतु भूतां विद्येश्वरीं निगमवाङ्मनसाति दूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललिता पञ्चकम् मा ललितार्पणमस्तु प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्मांकुशध्वज सुदर्शन लांछनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्त वेद्य विभवां करुणानवद्यां विश्वस्य सृष्टि विलय स्थिति हेतु भूतां विद्येश्वरीं निगमवाङ्मनसाति दूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः
सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललिता पञ्चकम् मा ललितार्पणमस्तु। प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललिता पञ्चकम् मा ललितार्पणमस्तु। प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानां
पुण्ड्रेक्षु चापकुसुमेषु श्रीणीर्दधानाम् प्रातर्नमामि ललिता चरणारविन्दम् भक्तेष्टदान निरतम् भवसिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवाम् ललिताम् भवानीम् त्रय्यन्तवेद्यविभवाम् करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूताम् विद्येश्वरीम् निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललितापञ्चकम् मा ललितार्पणमस्तु प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु श्रीणीर्दधानाम् प्रातर्नमामि ललिता चरणारविन्दम् भक्तेष्टदान निरतम् भवसिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवाम् ललिताम् भवानीम् त्रय्यन्तवेद्यविभवाम् करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूताम् विद्येश्वरीम् निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति
श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति। यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते। तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। ॐ श्रीललिता पञ्चकम् मा ललितार्पणमस्तु। प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलफालदेशम्। प्रातः भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानाम्। प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम्। प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम्। प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति। श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति। यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते। तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। ॐ श्रीललिता पञ्चकम् मा ललितार्पणमस्तु। प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलफालदेशम्।
प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्तांगुलीयलसदंगुलिपल्लवाढ्यां माणिक्यहेमवलयांगदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानां प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललितापञ्चकम् मा ललितार्पणमस्तु प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानां प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां
विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललितापञ्चकम् मा ललितार्पणमस्तु प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललितापञ्चकम् मा ललितार्पणमस्तु प्रातः स्मरामि ललितावदनारविन्दम्
बिम्बाधरं प्रिथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातः भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षुचापकुसुमेषु श्रीणीर्दधानाम् प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरेति कमलेति महेश्वरेति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् ॐ श्रीललितापञ्चकं मा ललितार्पणमस्तु।